चतुर्थः पाठः ओणमोत्सवः। ओणम केरल में मलयालियों द्वारा या दुनिया के किसी अन्य भाग में मनाया जाने वाला एक त्योहार है, जो महान राजा महाबली की घर वापसी का प्रतीक है। भारतवर्षे अनेके उत्सवः मन्यते। तेषु उत्सवेषु एकः प्रमुखः उत्सवः ओणमोत्सवः अस्ति। अयम् उत्सवः केरल राज्यस्य प्रमुखोत्सवः अस्ति। अस्मिन् उत्सवे केरल राज्यस्य ग्रामे ग्रामे नगरे नगरे च उल्लासः भवति। अयम् उत्सवः अगस्त मासे सितंबर मासे वा आयोज्यते। अयम् उत्सवः 10 दिन पर्यन्तं मन्यते। अस्मिन् अवसरे सर्वकारेण आयोजिता नौका धावन प्रतियोगिता विशेष रूपेण दर्शनीया भवति। प्रतियोगितायाः नौका अपि विशाला भवति। एकस्यां नौकायां शताधिकाः नाविकाः उपविशन्ति। द्रुतगत्या च नौकाः चालयन्ति। नौकानां प्रतियोगितां विलोक्य उपस्थितः जनसमूह आश्चर्ययुक्तः प्रसन्नः च भवति। यस्य समूहस्य नौका प्रतियोगितायां जयति सर्वकारः तस्मै पुरस्कारं यच्छति। नौका धावन प्रतियोगितां द्रष्टुं देश विदेशेभ्यः अनेके जनाः अत्र आगच्छन्ति। अस्मिन् उत्सवे बालिकाः मधुराणि गीतानि गायन्ति, नृत्यन्ति च। देवालयेषु उत्सवः भवन्ति। स्त्रियः पुष्पे रंगोली सज्जां कुर्वन्ति। अस्य उत्सवस्य प्रारम्भः केरल राज्यस्य वानम देवालयेन भवति। अयं देवालयः कोच्चि समीपे त्रिक्का करायाम् अस्ति। अस्य उत्सवस्य विषये एका कथा अस्ति। पुरा बलिः नामकः एकः नृपः आसीत्। सः महादानी आसीत्। एकदा तस्य दानशीलतां परीक्षितुं भगवान् विष्णुः वामन वेशं धृत्वा बलिः राज्यम् आगच्छत्। सः राजानं बलिं त्रीणि पदानि भूमिम् अयाचत्। बलिः असहत् सहर्षं भूमिदानं कर्तुं च तत्परः अभवत्। तदा भगवान् विष्णुः स्वविराट रूपम् आराधयत्। सः एकेन पदेन अंतरिक्षम्, द्वितीयेन च समस्त भूलोकम् अमात्, तृतीय पदाय स्थानम् न दृष्ट्वा राजा बलिः स्वकीयं शरीरम् अग्रे अकरोत्। भगवान् विष्णुः तं पाताल लोकं गन्तुम् अकथयत्। बलिः भगवन्तं विष्णु प्रार्थयत् यत् सः प्रतिवर्षं प्रजाः द्रष्टुं केरल प्रदेशम् आगन्तुम् इच्छति। अतः भगवतः विष्णुः आज्ञया राजा बलिः प्रतिवर्षं ओणम अवसरे केरल राज्यम् आगच्छति। केरल वासिनः विष्णुना सह बलेः पूजाम् अपि कुर्वन्ति। शब्दार्थाः। शब्द के अर्थ। जिज्ञासा, जानने की इच्छा। उत्सवः, त्योहार। उल्लासः, खुशी। सर्वकारेण, सरकार के द्वारा। अस्मिन् अवसरे, इस अवसर पर। नौका धावन प्रतियोगिता, नौका दौड़ प्रतियोगिता। नौका, नाव। नाविक, नाव चलाने वाला। शताधिका, 100 से अधिक। द्रुत गत्या, तेजी से। जनसमूहा, लोगों की भीड़। वामन देवालयेन, वामन के मंदिर से। महादानी, बड़ा दानी। वामन, बौना। पदानी, 3 पग। विराट रूपम, विराट रूप को। अंतरिक्षम, अंतरिक्ष को। भूलोकम, पृथ्वी का। अमात, माप डाला।
नई धातुएं मन, मनाना, उप जमा विश बैठना, मा मापना, ध्री धारण करना, युज जोड़ना, आ जमा युज आयोजित करना, चल जमा रिच चलाना, इश इच्छा करना, गम जाना, प्रत्यय शब्द द्रुज गत्या द्रुत जमागत जमा टाप, विलोक्य वी जमा लोक जमा लेप, परीक्षितुम परी जमा ईक्ष जमा तुमुन, कर्तुम क्री जमा तुमुन, दृष्टुम दृश जमा तुमुन। केवलम पठनाय स्वर कोकिला लता। स्वर कोकिला लता मंगेशकर महोदया सर्वाधिका लोकप्रिया गायिका आसीत्। अस्याः जन्म मध्य प्रदेशस्य इंदौर नगरे पंडित दीनानाथ मंगेशकरस्य गृहे अभवत्। अस्याः परिवारे भ्राता हृदयनाथ मंगेशकरः, भगिन्यः उषा मंगेशकर, मीना मंगेशकर, आशा मंगेशकर भोसले च आसन्। सर्वे अपि स्व आजीविकार्थं संगीत कलाम चयनितवन्तः। लता महोदयः विंशत्यधिकासु भाषासु गीतानि गीतानि। भारतीय चलचित्रेषु पार्श्व गायिका रूपेण लता महोदया षड् दशक पर्यन्तं गायनं कृतवती। लता महोदयायाः स्वरस्य प्रशंसकाः न केवलं भारतवर्षे अपितु संपूर्णे जगति वर्तन्ते। एषा महोदया भारत सर्वकारेण भारतरत्नं पुरस्कारेण सम्मानिता। लता महोदयायाः अधिकतरः समयः महाराष्ट्र प्रान्तस्य मुंबई इति नगरे व्यतीतवान्। लता महोदया न केवलं भारतीय चलचित्रेषु गीतानां गायनं कृतवती, अपितु अनेकेषु चलचित्रेषु अभिनयमपि कृतवती। तेषु चलचित्रेषु अनया अभिनयं विहितम् आसीत्। तेषु मंगला गौर, गजाभाव, जीवन यात्रा, छत्रपति शिवाजी इत्यादीनि चलचित्राणि प्रमुखानि सन्ति। लता महोदया स्वप्रशंसनीयेन कार्येण अनेके पुरस्काराः अर्जितः, येषु फिल्म फेयर पुरस्काराः, राष्ट्रीय पुरस्काराः, महाराष्ट्र सर्वकारस्य पुरस्काराः, दादा साहब फाल्के पुरस्काराः, पद्म विभूषण पुरस्काराः, राजीव गांधी पुरस्काराः, नूर जहां पुरस्काराः, भारतस्य सर्वोच्च नागरिक पुरस्काराः, भारत रत्नम महाराष्ट्र भूषणम च सन्ति। फरवरी मासस्य षष्ठे दिनांके रविवासरे 2022 ख्रीष्टाब्दे ब्रीच केंडी चिकित्सालये स्वर कोकिलायाः जीवन लीला समाप्ता जाता। लता दीदी इति नामना प्रसिद्धा स्वर कोकिला लता धन्या।